अथ देव्याः कवचम् ॐ श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः चामुण्डा देवता आज्ञाशोकतमातरो बीजं दिग्बन्धस्देवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सरस्वतीपाठाङ्गत्वेन जपे विनियोगः। ॐ नमः चण्डिकायै। मार्कण्डेय उवाच ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्यकस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु वचं पुण्यं त्रच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पंचम स्कन्ददमातेति षष्ठं कात्यायनीचित सप्तमं कालरात्रीति महाघोरीति चाष्टमं नवमं सिद्धदिदात्री च नवदुर्गाः प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणेव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरुणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते कियचिदशुभम्र-अणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि। येषुव्यक्त्यासमृतानूनं तेषां वृद्धिः प्रजायते ये त्वामस्मरन्ति देवेशि रक्षसे तान् न संशयः। प्रेत समस्ता तुचा मुंडा वाराही महिषासना ऐन्द्रिगज समारूढ़ा वैष्णवी गरुड़ासना माहेश्वरी वृषारूढ़ा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढ़ा सर्वाभरणभूषिता इत्येतामातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्ता युधा नित्यं देवानां च हिताय वे। नमस्ते अस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धधिनी। प्रात्यां रक्षतु मामेन्द्रि याज्ञेयामग्निदेवतां दक्षिणे अवतु वाराही नैऋत्यां खड्गधारिणी प्रतीच यां वारुणी रक्षेद् वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्म अणिमे रक्षे दधस्ताद्वेषणवी तथा एवं दश दिशो रक्षे चामुण्डा शववाहना जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे च पराजिता शिखामुद्योतिनी रक्षे धूमामूर्ध्नेव व्यवस्थिता मालाधरी ललाटे च भ्रुवोर्रक्षे यशस्विने त्रिनेत्रा च भुवोर्मध्ये यं घण्टा च नासिके शङ्खिनी च चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्करी
नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जीवायां च सरस्वती दन्तान् रक्षतु कौमारी कंठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कंठे नलिकां न लकुबरी स्कन्ध्यो खड्गिनी रक्षेत् बाहुमेव द्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीषु च नखाय शूलेश्वरी रक्षेत् कुक्षो रक्षेत् कुलेश्वरी स्तनो रक्षेन् महादेवी मनशोकविनाशिनी हृदये ललिता देवी उदरेषु लधारिणी नाभो च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढं गुदे महिषवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्गे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्ना रहसिंही च पादपृष्ठे तु तेजसी पादाङ्गुली सुश्री रक्षेत् पादाधस्तलवासिनी नखान् द्रष्टा कराली च केशांश्चेवोधर वकेशिनी रमकूपेषु कौबेरीत वचं वागीश्वरी तथा रक्तमञ्जा वसामानसान् न्यस्थे मेधांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कवे चूडामणिस तथा ज्वालामुखी नखज्वाला मभेदिया सर्वसन्धिषु शुक्रं ब्रह्म अणिमे रक्षे च छायां छत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्षन् मे धर्मधारिणी प्राणापानो तथा व्यान मुदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभनं रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयुरक्षतु वाराही धर्मं रक्षतु वैष्णवी यशकीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्रा अणिमे रक्षेत् पशून्मेर अक्षचण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पंथानं सुपथा रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मी लक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यतस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदिच्छेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयसार्वकामिकः यं यं चिन्तते कामं तं तं प्राप्नोति निश्चितं परमेश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः देवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेद्वर्षशतं साग्रमपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लुता विस्फोटकादयः स्थावरं जङ्गमं चैव
કત્રિમં ચાપि યદ વિષમ અભિચારાણિ સર્વાણિ મંત્રયંત્રાણિ ભૂતલે ભૂચરા ખેચરાશ્ચૈવ જલજાશ્ચોપદેશિકાઃ સહજા કુલજા માલા ડાકિની શાકિની તથા અંતરિક્ષચરાગોરા ડાકિન્યશ્ચ મહાબલાઃ ગ્રહભૂત પિશાચાશ્ચ યક્ષગંધર્વરાક્ષસાઃ બ્રહ્મરાક્ષસવેતાલાઃ કુષ્માંડાભૈરવાદયઃ નશ્યन्ति દર્શનાत् તસ્ય કવચે હયદિ સમસ્થિતે માનોન્નતિર્ભવેદરાજ્ઞસ્ તેજો વૃદ્ધિકરં પરમ યશસા વર્ધતે સોऽપી કીર્તિમંડી તભૂતલે જપેત સપ્તશતીં ચંડીં કૃત્વા તુ કવચં પુરા યાવદ્ભૂમંડलं ધત્તે શશેલવનકાનनं તાવત્તિષ્ઠતિ મેદિન્યાं સन्तતિः પુત્રપૌત્રિકી દેહાન્તે પરમમસ્થાनं યત્સુરેરપि દુર્લભં પ્રાપ્નોતિ પુરુષો નિત્યં મહામાયાપ્રસાદતઃ લભતે પરમં રૂપં શિવેન સહ મોદતે મનસા ચિંતયેત કાર્યં તત્સર્વં સફलं ભવેत् ઇતિ દેવ્યા કવચम् શ્રીજગદંબાર્પણમસ્તુ।